कदम्बवनचारिणीं मुनिकदम्बकादम्बिनीं निदम्बजितभूधरां सुरनिदम्बिनीं सेविदां नवाम्बुरहलोचनाम् अभिनवाम्बुदश्यामलां त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीमाश्रये कदम्बवनवासिनीं कनकवल्लगीधारिणीं महार्हमणिहारिणीं मोहसमुल्लसद्वारुणीं दयाविभवकारिणीं दयितपार्श्वसञ्चारिणीं त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीमाश्रये कदम्बवनशालया कुजभरोल्लसन्मालया कुजोपमितशैलया गुरुकृपालसद्वेलया मदारुणकपोलया मधुरगीतवाचालया कयाभिगननीलया कवचिदावयं लीलया कदम्बवनमध्यगां कनकमण्डलोपस्थितां षडम्बुरुहवासिनीं सततसिद्धसौदामिनीं विडम्बितजपारुचिं विगजचन्द्रचूडामणिं त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीमाश्रये कुजाञ्चितविपञ्चिकां कुटिलकुन्दलालङ्कृतां कुशेषशयिनिवासिनी कुटिलचित्तविद्वेषिणीं मदारुणविलोचनां मनसिजारिसम्मोहिनीं मदङ्गमुनिकन्यकां मधुरभाषिणीमाश्रये स्मरेत्प्रथमपुष्पिणीं रुधिरबिन्दुनीलाम्बरां गृहीतमधुपात्रिकां मधुविकूर्णनेत्राञ्जलां घनस्तनभरोन्नतां गलितचूलिकां श्यामलां त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीमाश्रये सकुङ्कुमविलेपनामलिकचुम्बिककस्तूरिकां समन्दहसिदेशणां सशरचापपाशाङ्कुशां अशेषजनमोहिनीं अरुणमाल्यभूषाम्बरां जपाकुसुमभासुरां जपविधौ स्मराम्बिकां पुरन्दरपुरन्द्रिका चिगुरबन्धसैरन्द्रिका पितामहपतिव्रता पडुपडीरचर्चारथां मुकुन्दरमणिमणीलसदलं क्रियाकारिणीं भजामि भुवनाम्बिकां सुरवधूलिकाचेडिकाम्।